अथ श्री पितृगाथास्तोत्रम्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततो जायेत् विष्णवालयविलेपनः। सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यते उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति। विष्णवावसथ चित्रकृत्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततो जायेत् विष्णवालयविलेपनः। सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यते उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति। विष्णवावसथ चित्रकृत्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततो जायेत् विष्णवालयविलेपनः। सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यते उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति। विष्णवावसथ चित्रकृत्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चिद्
विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः
अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः
करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत् इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः सम्मार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिदम् महापातकयुक्तो वा पातके चोपपातके विमुक्तपापो भवति विष्णवावसथ चित्रकृत्